श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डम् 31 सर्गः। स कामिनं दीनमदीनसत्त्वं शोकाभिपन्नं समुदीर्णकोपं नरेन्द्रसूनुः नरदेवपुत्रं रामानुजः पूर्वजमित्युवाच। न वानरः स्थास्यति साधुवृत्ते न मन्यते कर्मफलानुषङ्गान् न भोक्ष्यते वानरराज्यलक्ष्मी तथा हि न अतिक्रमते अस्य बुद्धिः। मतिच्छयात् ग्राम्यसुखेषु सक्तः तव प्रसादात् प्रतिकारबुद्धिः। हतो अग्रजं पश्यतु वीरवालिनं न राज्यमेवं विगुणस्य देयं न धारये कोपमुदीर्णवेगं निघन्मि सुग्रीवम् असत्यमद्य। हरिप्रवीरैः सह वालिपुत्रः नरेन्द्रपुत्र्या विजयं करोतु तम् बाणासनम् उत्पतन्तं निवेदित अर्थं रणचण्डकोपम् उवाच रामः परवीरहन्ता स्ववीक्षितं स अनुनयं च वाक्यं न हि वै त्वद्विदो लोके पापमेवं समाचरेत् कोपमार्येण यो हन्ति स वीरः पुरुषोत्तमः न इदम् अत्र त्वया ग्राह्यं साधुवृत्तेन लक्ष्मण तां प्रीतिम् अनुवर्तस्व पूर्ववत् वृत्तं च सङ्गतं साम उपोहितया वाचा रुक्षाणि परिवर्जयन् वक्तुमर्हसि सुग्रीवं व्यतीतं कालपर्यये सो अग्रजेन अनुशिष्ट अर्थः यथावत् पुरुषऋषभः प्रविवेशपुरीं वीरः लक्ष्मणः परवीरः ततः शुभमतिः प्राज्ञः भ्रातुः प्रियहिते रतः लक्ष्मणः परिसंरब्धः जगाम भवनं कपेः शक्रभासा बाणासनप्रख्यं धनुः काल अन्तकोपमं प्रगृह्य गिरिशृङ्गामं मन्दरः सानुमानिव यथा उक्तकारी वचनमुत्तरं चैव सोत्तरं बृहस्पतिसमो बुद्ध्या मत्वा रामानुजः तदा कामक्रोधसमुत्तेन भ्रातुः क्रोधाग्निनावृतः प्रभञ्जन इव अपि अप्रीतः प्रययौ लक्ष्मणः ततः सालताल अश्वकर्णांश्च तरसा पातयन् बलात् पर्यस्यन् गिरिकूटानि द्रुमान् अन्यांश्च वेगितः शिराश्चशकलीकुर्वन् पद्भ्यां गज इव आशुगः दूरमेकपदं त्यक्त्वा ययौ कार्यवशाद्धृतं तामपश्यद्बल आकीर्णां हरिराजमहापुरीं दुर्गामिक्ष्वाकुशार्दूलः किष्किन्धां गिरिसङ्कटे रोषात् प्रस्फुरमाण ओष्ठः सुग्रीवं प्रति लक्ष्मणः ददर्श वानरान् भीमान् किष्किन्धायां बहिश्चरान् तं दृष्ट्वा वानराः सर्वे लक्ष्मणं पुरुषऋषभं शैलशृङ्गानि शतशः प्रवृद्धांश्च महीरुहान् जगृहुः कुञ्जरप्रख्याः वानराः पर्वतान्तरे तान् गृहीतप्रहरणान् सर्वान् दृष्ट्वा तु लक्ष्मणः बभूव दिविगुणं क्रुद्धः बहु इन्धन इव अनलः तं ते भयपरीताङ्गाः क्षुब्धं दृष्ट्वा प्लवङ्गमाः कालमृत्युयुगान्त आभं शतशः विद्रुतादिशः ततः सुग्रीवभवनं प्रविश्य हरिपुङ्गवाः क्रोधमागमनं चैव लक्ष्मणस्य निवेदयन् तारया सहितः कामे सक्तः कपिवृषः तथा न तेषां कपिसिंहानां शुश्राववचनं तदा ततः सचिवसन्दिष्टा हरयः रोमहर्षणाः गिरिकुञ्जरमेघ आबाः नगरात् निर्ययुः तदा नगदंष्ट्रायुधाः सर्वे वीराः विकृतदर्शनाः सर्वे शार्दूलदंष्ट्राश्च सर्वे विवृतदर्शनाः दशनागबलाः केचित् दशगुणोत्तराः केचित् नागसहस्रस्य बभूवुः तुल्यवर्चसः ततस्तैः कविभिः व्याप्तं द्रुमहस्तैः महाबलैः अपश्यत् लक्ष्मणः क्रुद्धः किष्किन्धां तां दुरासदां ततस्ते हरयः सर्वे प्राकारपरिकान्तरात् निष्क्रम्य उदग्रसत्त्वाः तु तस्तुः आविष्कृतं तदा सुग्रीवस्य प्रमादं च पूर्वजस्य अर्थम् आत्मवान् दृष्ट्वा क्रोधवशं वीरः पुनरेव जगामसः स दीर्घ उष्णं महत् उश्वासः कोपसंरक्तलोचनः बभूव नरशार्दूलः स धूम इव पावकः बाणशल्यस्फुरत् जिह्वः सायक आसनभोगवान् स्वतेजो विषसम्भूतः पञ्चास्य इव पन्नगः तं दीप्तम् इव कालाग्निं नगेन्द्रम् इव कोपितं सम् आसाद्य अङ्गदः त्रासात् विषादम् अगमत्परं सः अङ्गदं रोषताम्राक्षः सन्दिदेश महायशाः सुग्रीवः कथ्यतां वत्स मम आगमनम् इत्युत एष रामानुजः प्राप्तः त्वत्सकाशं मरिन्दम भ्रातुः व्यसनसन्तप्तः द्वारि तिष्ठति लक्ष्मणः
तस्य वाक्यं यदि रुचिः क्रियतां साधु वानर इत्युक्त्वा शीघ्रमागच्छ वत्सवाक्यम् अरिन्दम। लक्ष्मणस्य वचः श्रुत्वा शोकाविष्टः अङ्गदः अब्रवीत् पितुः समीपमागम्य सौमित्रिः अयमागतः। अतः अङ्गदः तस्य सुतीव्रवाचा सम्भ्रान्तभावः परिदीनवक्त्रः निर्गत्य पूर्वं नृपतेः तरस्वी ततो रुमायाः चरणो ववन्दे। सङ्गृह्य पादौ पितुः उग्रतेजः जग्राहमातुः पुनरेव पादौ रुमायाश्च निपीडयित्वा निवेदयामास ततस्तदर्थं। स निद्रकालान्तसंवीतः वानरः न विबुद्धवान् बभूव मदमत्तश्च मदनेन च मोहितः। ततः किलकिला शब्दं चक्रुः लक्ष्मणं प्रेक्ष्य वानराः प्रासादयन्तः तं क्रुद्धं भयमोहितचेतसः। ते महोगनिभं दृष्ट्वा वज्र अशनिसमस्वनं सिंहनादं समं चक्रुः लक्ष्मणस्य समीपतः। तेन शब्देन महता प्रत्यबुध्यत वानरः मदविह्वलताम्राक्षः व्याकुलः सड्विभूषणः। अथ अङ्गदवचः श्रुत्वा तेन एव च समागतौ मन्त्रिणौ वानरेन्द्रस्य सम्मत उदारदर्शनौ प्लक्षश्चैव प्रभावश्च मन्त्रिणौ अर्थधर्मयोः। वक्तुम् उच्च अवचं प्राप्तं लक्ष्मणं तौ सशंसतुः प्रसादयित्वा सुग्रीवं वचनैः सार्थनिश्चितैः। आसीनं पर्युपासीनौ यथाशक्रं मरुत्पतिं सत्यसन्धौ महाभागौ भ्रातरौ रामलक्ष्मणौ मनुष्यभावं सम्प्राप्तौ राज्यार्हौ राज्यदायिनौ। तयोः एकः धनुष्पाणिः द्वारी तिष्ठति लक्ष्मणः यस्य भीताः प्रवेपन्तः नादान् मुञ्चति वानराः। स एष राघवभ्राता लक्ष्मणः वाक्यसारथिः व्यवसायरतः प्राप्तः तस्य रामस्य शासनात्। अयं च तनयः राजन् तारायाः दयितो अङ्गदः लक्ष्मणेन सकाशं ते प्रेषितः त्वरया अनग। सो अयं रोषपरीताक्षः द्वारी तिष्ठति वीर्यवान् वानरान् वानरपतेः चक्षुषा निर्दहन्निव। तस्य मूर्ध्ना प्रणामं त्वं स पुत्र सखबान्धवः गच्छ शीघ्रं महाराज रोषो हि अद्य उपशाम्यतां। यथा हि रामः धर्मात्मा तत्कुरुष्व समाहितः राजन् तिष्ठ स्वसमये भव सत्यप्रतिश्रवः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 31 सर्गः। सीतारामाभ्यां नमः। 32 सर्गः। अङ्गदस्य वचः श्रुत्वा सुग्रीवः सचिवैः सह लक्ष्मणं कुपितं श्रुत्वा मुमोच आसनमात्मवान्। स च तान् अब्रवीद्वाक्यं निश्चित्य गुरुलाघवं मन्त्रकुशलः मन्त्रेषु परिनिष्ठितः। न मे दुर्व्याहृतं किञ्चित् न अपि मे दुरनुष्ठितं। लक्ष्मणः राघवभ्राता क्रुद्धः किमिति चिन्तये असुहृद्भिः मम अमित्रैः नित्यम् अन्तरदर्शिभिः मम दोषान् असम्भूतान् श्रावितः राघवानुजः। अत्र तावद् यथा बुद्धिः सर्वैः एव यथा विधि भावस्य निश्चयः तावद् विज्ञेयः निपुणं शनैः। न खलु अस्ति मम त्रासः लक्ष्मणाद्नापि राघवात् मित्रं स्वस्थानकुपितं जनयति एव सम्भ्रमं। सर्वथा सुकरं मित्रं दुष्करं प्रतिपालनम् अनित्यत्वात् तो चित्तानां प्रीतिः अल्पे अपि विद्यते। अतो निमित्तं त्रस्तो अहं रामेण तु महात्मना यन्मम उपकृतं शक्यं प्रतिकर्तुं न तत्मया। सुग्रीवेण एव मुक्ते तो हनुमान् हरिपुङ्गवः उवाच स्वेन तर्केण मध्ये वानरमन्त्रिणा सर्वथा नयेतदाश्चर्यं यत्त्वं हरिगणेश्वर न विस्मरसि सुस्निग्धम् उपकारं कृतं शुभं। राघवेण तु वीरेण भयम् उत्सृज्य दूरतः त्वत्प्रियार्थं हतो वाली शक्रतुल्यपराक्रमः। सर्वथा प्रणयात् क्रुद्धः राघवः न अत्र संशयः भ्रातरं सम्प्रहितवान् लक्ष्मणं लक्ष्मीवर्धनं। त्वं प्रमत्तः न जानीषे कालं कालविदाम्बर पुल्लसप्तच्छदश्यामा प्रवृत्ता तु शरत्शुभा। निर्मलग्रहनक्षत्राः द्यौः प्रनष्टबलाहकाः प्रसन्नाश्च दिशः सर्वाः सरितश्च सरांसि च। प्राप्तमुद्योगकालं तो न अवैषि करिपुङ्गवत्
त्वं प्रमत्त इति व्यक्तं लक्ष्मणो अयमिह आगतः आर्तस्य हृतदारस्य पुरुषान्तरात् वचनं मर्शनीयन्ते राघवस्य महात्मनः कृत अपराधस्य हि ते न अन्यत् पश्यामि अहं क्षमम् अन्तरेण अञ्जलिं बद्ध्वा लक्ष्मणस्य प्रसादनात् निर्युक्तैः मन्त्रिभिः वाच्यः हि अवश्यं प्रार्थिवः हितम् इत एव भयं त्यक्त्वा ब्रवीमि अवधृतं वचः अभिक्रुद्धः समर्थो हि चापमुद्यम्य राघवः स देव असुरगन्धर्वं वशे स्थापयितुं जगत् न स चमः कोपयितुं यः प्रसाद्य पुनर्भवेत् पूर्व उपकारं स्मरता कृतज्ञेन विशेषतः तस्य मूर्ध्ना प्रणम्य त्वं स पुत्र सुहृज्जनः राजन् तिष्ठ स्वसमये भर्तुः भार्या इव तद्वशे न रामानुज शासनं त्वया कपीन्द्रयुक्तं मनसा अपि अपोहितुं मनोहिते ज्ञास्यति मानुषं बलं स राघवस्य अस्य सुरेन्द्रवर्चसः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 32 सर्गः सीतारामाभ्यां नमः 33 सर्गः अथ प्रतिसमादिष्टः लक्ष्मणः परवीरः प्रविवेश गुहां रम्यां किष्किन्धां रामशासनाद्वारस्थाः हरयः तत्र महाकायाः महाबलाः बभूः लक्ष्मणं दृष्ट्वा सर्वे प्राञ्जलयः स्थिताः निःश्वसन्तं तु तं दृष्ट्वा क्रुद्धं दशरथात्मजं बभूवुः हरयः त्रस्ताः न च एनं पर्यवारयन् सतां रत्नमयीं दिव्यां श्रीमान् पुष्पितकाननां रम्यां रत्नसमाकीर्णां ददर्श महतीं गुहां हर्म्यप्रासादसम्बादां नानारत्ना उपशोभितां सर्वकामफलैः वृक्षैः पुष्पितैरुपशोभितां देवगन्धर्वपुत्रैश्च वानरैः कामरूपिभिः दिव्यमाल्याम्बरधरैः शोभितां प्रियदर्शनैः चन्दन अगुरुपद्मानां गन्धैः सुरभिगन्धितां मैरेयाणां मधूनां च सम्मोदित महापथा विन्ध्यमेरुगिरिप्रख्यैः प्रासादैः न एकभूमिभिः ददर्श गिरिनद्यश्च विमलाः तत्र राघवः अङ्गदस्य गृहं रम्यं मैन्दस्य द्विविधस्य च गवयस्य गवाक्षस्य गजस्य शरभस्य च विद्युन्मालेश्च सम्पातेः सूर्याक्षस्य हनुमतः वीरबाहोः सुबाहोश्च नलस्य च महात्मनः कुमुदस्य सुषेणस्य तारजाम्बवतो तथा दधिवक्त्रस्य नीलस्य सुपाटलसुनेत्रयोः एतेषां कविमुख्यानां राजमार्गे महात्मनां ददर्श गुहमुख्यानि महासाराणि लक्ष्मणः पाण्डुर अभ्रप्रकाशानि गन्धमाल्ययुतानि च प्रभूतधनधान्यानि स्त्रीरत्नैः शोभितानि च पाण्डुरेण तु शैलेन परिक्षिप्तं दुरासदं वानरेन्द्रगृहं रम्यं महेन्द्रसदनोपमं शुक्लैः प्रसादशिखरैः कैलासशिखरोपमैः सर्वकामफलैः वृक्षैः पुष्पितैः उपशोभितं महेन्द्रदत्तैः श्रीमद्भिः नीलजीमूतसन्निभैः दिव्यपुष्पफलैः वृक्षैः शीतछायैः मनोरमैः हरिभिः संवृतद्वारं बलिभिः शस्त्रपाणिभिः दिव्यमाल्यावृतं शुभ्रं तप्तकाञ्चनतोरणं सुग्रीवस्य गुहं रम्यं प्रविवेश महाबलः वार्यमाणः सौमित्रिः महा अभ्रमिव भास्करः स सप्तकक्ष्या धर्मात्मा यान आसनसमावृताः ददर्श सुमहद्गुप्तं ददर्श अन्तःपुरं महत् हैमराजतपर्यङ्कैः बहुभिश्च वरासनैः महार्हस्तरणोपेतैः तत्र समावृतं प्रविशन्येव सततं शुश्राव मधुरस्वनं तन्त्रीगीतसमाकीर्णं समतालपदाक्षरं बह्वीश्च विविधाकाराः रूपयौवनगर्विताः स्त्रियः सुग्रीवभवने ददर्श स महाबलः दृष्ट्वा अभिजनसम्पन्नाः तत्र माल्यकृतस्रजः वरमाल्यकृतव्यग्राः भूषणोत्तमभूषिताः न अतृप्तान् न अति च अव्यग्रान् न अनुदात्तपरिच्छदान् सुग्रीव अनुचरांशापि लक्षयामास लक्ष्मणः कूजितं नो पुराणां च काञ्चीनां निस्वनं तथा स निशम्य ततः श्रीमान् सौमित्रिः लज्जितो अभवत् रोषवेगप्रकुपितः श्रुत्वा च आभरणस्वनं चकार ज्यास्वनं वीरः दिशशब्देन पूरयन्
चारित्रेण महाबाहुः अपकृष्टः स लक्ष्मणः तस्थौ एकान्तमाश्रित्य रामकोपसमन्वितः तेन चापस्वनेन अथ सुग्रीवः प्लवगादिवः विज्ञाय आगमनं त्रस्तः स चचाल वर आसनात् अङ्गदेन यथा मुह्यं पुरस्तात् प्रतिवेदितं सुव्यक्तमेष सम्प्राप्तः सौमित्रिः भ्रातृवत्सलः अङ्गदेन समाख्यातः जास्वनेन च वानरः बुबुधे लक्ष्मणं प्राप्तं मुखं च अस्य व्यशुष्यत ततस्तारां हरिश्रेष्ठः सुग्रीवप्रियदर्शनम् उवाच हितम् अव्यग्रह त्राससम्भ्रान्तमानसः किं रुट्खाराणां शुभ्रो प्रकृत्या मृदुमानसः स रोष इव सम्प्राप्तः येन अयं राघव अनुजः किं पश्यसि कुमारस्य रोषस्थानम् अनिन्दिते न खलु अकारणे कोपम् आहरेत् नरपुङ्गवः यदि अस्य कृतम् अस्माभिः बुध्यसे किञ्चिदप्रियं तद्बुद्ध्या सम्प्रदार्य आशु क्षिप्रमेव अभिधीयत अथवा स्वयमेव येनं द्रष्टुम् अर्हसि भामिनि वचनैः सान्त्वयुक्तैश्च प्रसादयितुम् अर्हसि तद्दर्शने विशुद्धात्मा न स्म कोपं करिष्यति न हि स्त्रीषु महात्मानः क्वचित् कुर्वन्ति दारुणं त्वया त्वैः उपक्रान्तं प्रसन्न इन्द्रियमानसं ततः कमलपत्राक्षं द्रक्ष्यामि अहमरिन्दमं सा प्रस्खलन्ती मदविह्वलाक्षी प्रलम्ब काञ्चीगुणहेमसूत्रा स लक्षणा लक्ष्मणसन्निधानं जगामतारा नमित अङ्गयष्टिः सतां समीक्ष्य एव हरीशपत्नी तस्थौ उदासीनतया महात्मा अवाङ्मुखः भूतमरुजेन्द्रपुत्रः स्त्रीसन्निकर्षात् विनिवृत्तकोपः सापानयोगाच्च निवृत्तलज्जा दृष्टिप्रसादाच्च नरेन्द्रसूनोः उवाच तारा प्रणयप्रगल्भं वाक्यं महार्तं परिशान्तरूपं किं कोपमूलं मनुजेन्द्रपुत्र कस्तेन सन्तिष्ठति वाग्निदेशे कः शुष्कवृक्षं वनमापतन्तं दावाग्निम् आसीदति निर्विशङ्कः स तस्या वचनं श्रुत्वा सान्त्वपूर्वम् अशङ्कितः भूयः प्रणयदृष्टार्थं लक्ष्मणः वाक्यमब्रवीत् किम् अयं कामवृत्तः ते लुप्तधर्मार्थसङ्ग्रहः भर्ता भर्तृहिते युक्तः न च येनम् अवबुध्यसे न चिन्तयति राज्यार्थं सः अस्मान् शोकपरायणान् स अमात्य परिषत् तारे काममेव उपसेवते स मांसांश्चतुरः कृत्वा प्रमाणं प्लवगेश्वरः व्यतीतान् स्थान् मद उदग्रह विहरन् अवबुध्यते न हि धर्मार्थसिद्ध्यर्थं पानमेवं प्रशस्यते पानाद् अर्थश्च कामश्च धर्मश्च परिहीयते धर्मलोपः महान् तावत् कृते हि अप्रतिकुर्वतः अर्थलोपश्च मित्रस्य नाशे गुणवतः महान् मित्रं हि अर्थगुणश्रेष्ठं सत्यधर्मपरायणं तद्वयं तु परित्यक्तं न तु धर्मे व्यवस्थितं तदेवं प्रस्तुते कार्ये कार्यमस्माभिः उत्तरं तत्कार्यं कार्यतत्त्वज्ञे त्वम् उदाहर्तुम् अर्हसि सा तस्य धर्मार्थसमाधियुक्तं निशम्य वाक्यं मधुरस्वभावं तारा गत अर्थे मनुजेन्द्रकार्ये विश्वासयुक्तं तमुवाच भूयः न कोपकालः क्षितिपालपुत्र न चापि कोपः स्वजने विधेयः त्वदर्थकामस्य जनस्य तस्य प्रमादमपि अर्हसि वीरसोढुं कोपं कथं नाम गुणप्रकृष्टः कुमार कुर्याद् अपकृष्टसत्त्वे कः त्वद्विदः कोपवशं हि गच्छेत् सत्त्व अवरुद्धः तपसः प्रसूतिः जानामि कोपं हरिवीरबन्धोः जानामि कार्यस्य च कालसङ्गं जानामि कार्यं त्वयत्कृतं नख तच्चापि जानामि यदत्र कार्यं तच्चापि जानामि तथापि शक्यं बलं नरश्रेष्ठशरीरजस्य जानामि यस्मिंश्च जने अवबद्धं कामेन सुग्रीवमसक्तमद्य न कामतन्त्रे तव बुद्धिरस्ति त्वं वै यथा मन्युवशं प्रपन्नः न देशकालो हि यथार्थधर्मौ अवेक्षते कामरतिः मनुष्यः तं कामवृत्तं मम सन्निकृष्टं काम अभियोगाच्च विमुक्तलज्जं क्षमस्व तावत् परवीरहन्तः
त्वद्भ्रातरं वानरवंशनाथं महर्षयः धर्म तपो अभिरामाः काम अनुकामाः प्रतिबद्धमोहाः अयं प्रकृत्या चपलः कपिस्तो कथं न सज्जेत सुखेषु राजा इत्येवमुक्त्वा वचनं महार्तं सा वानरी लक्ष्मणमप्रमेयं पुनः सखेदं मदविह्वलाक्षी भर्तृहितं वाक्यमिदं बभाषे उद्योगस्थो चिर आज्ञप्तः सुग्रीवेण नरोत्तम कामस्यापि विधेयेन तव अर्थप्रतिसादने आगता हि महावीर्याः हरयः कामरूपिणः कोटिः शतसहस्राणि नानानगविना निवासिनः तदा आगच्छ महाबाहो चारित्रं रक्षितं त्वया अच्छलं मित्रभावेन सतां दार अवलोकनं तारया च अभ्यनुज्ञातः त्वरया वापि चोदितः प्रविवेश महाबाहो अभ्यन्तरम् अरिन्दमः ततः सुग्रीवमासीनं काञ्चने परमासने महार्घस्तरणोपेते ददर्श आदित्यसन्निभं दिव्याभरणचित्राङ्गं दिव्यरूपं यशस्विनं दिव्यमाल्याम्बरधरं महेन्द्रम् इव दुर्जयं दिव्याभरणमाल्याभिः प्रमदाभिः समावृतं सम्रब्धतररक्ताक्षः बभूव अन्तकसन्निभः रुमां तु वीरः परिरभ्यद्गाढं वरासनस्थः वरहेमवर्णः ददर्श सौमित्रिम् अधीनसत्त्वं विशालनेत्रः स विशालनेत्रम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 33 सर्गः सीतारामाभ्यां नमः। 34 सर्गः तम् अप्रतिहतं क्रुद्धं प्रविष्टं पुरुषशवं सुग्रीवः लक्ष्मणं दृष्ट्वा बभूव व्यथितेन्द्रियः क्रुद्धं निःश्वसमानं तं प्रदीप्तं इव तेजसा भ्रातुर्व्यसनसन्तप्तं दृष्ट्वा दशरथात्मजम् उत्पपाद हरिश्रेष्ठः हित्वा सवर्णमासनं महान् महेन्द्रस्य यथा अलङ्कृत इव ध्वजः उत्पतन्तम् अनुपेतुः रुमा प्रभृतयः स्त्रियः सुग्रीवं गगने पूर्णं चन्द्रं तारागणा इव संरक्तनयनः श्रीमान् सञ्चचार कृताञ्जलिः बभूव अवस्थितः तत्र कल्पवृक्षो महानिव रुमा अद्वितीयं सुग्रीवं नारी मध्यगतं स्थितम् अब्रवीत् लक्ष्मणः क्रुद्धः सा तारं शशिनं यथा सत्त्व अभिजनसम्पन्नः स अनुक्रोशः जितेन्द्रियः कृतज्ञः सत्यवादी च राजा लोके महीयते यः तु राजा स्थितः अधर्मे मित्राणाम् उपकारिणां मिथ्याप्रतिज्ञां कुरुते को नृशंसतरः ततः शतम् अश्व अनृते हन्ति सहस्रं तु गव अनृते आत्मानं तु स्वजनं हन्ति पुरुष अनृते पूर्वं कृतार्थः मित्राणां न तत्प्रतिकरोति यः कृतज्ञः सर्वभूतानां स बध्यः प्लविगेश्वर गीतो अयं ब्रह्मणः श्लोकः सर्वलोकनमस्कृतः दृष्ट्वा कृतज्ञं क्रुद्धेन तन्निबोध प्लवङ्गम गोग्ने चैव सुरापे च चौरे भग्नव्रते तथा निष्कृतिः विहिताः सद्भिः कृतज्ञे नास्ति निष्कृतिः अनार्यः त्वं कृतज्ञश्च निमित्यवादी च वानर पूर्वं कृतार्थः रामस्य न तत्प्रतिकरोषि यत् ननु नाम कृतार्थेन त्वया रामस्य वानर सीताया मार्गणे यत्नः कर्तव्यः कृतम् इच्छता सत्वं ग्राम्येषु भोगेषु सक्तः मिथ्याप्रतिश्रवः न त्वां रामः विजानीते सर्पं मण्डूकराविणं महाभोभागेन रामेण पापः करुणवेदिनः हरीणां प्रापितः राज्यं त्वं दुरात्मा महात्मना कृतं चेत् न अतिजानीषे राघवस्य महात्मनः सद्यः त्वं निशितैः बाणैः हतः द्रक्ष्यसि वालिनं न च सङ्कुचितः पन्था येन वाली हतो गतः समये तिष्ठ सुग्रीव मा वालिपतम् अन्वगाः नूनमिश्वाकुवरस्य कार्मुकात् शरांशतान् पश्यसि वज्रसन्निभान् ततः सुखं नाम विषेवसे सुखी न रामकार्यं मनसा अवेक्षसे इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 34 सर्गः सीतारामाभ्यां नमः। 35 सर्गः तथा ब्रुवाणं सौमित्रं प्रदीप्तमिव तेजसा अब्रवीत् लक्ष्मणं तारादिपरिबाणना न एवं लक्ष्मण वक्तव्यः न अयं परुषमर्हति हरीणामीश्वरः श्रोतुं तव वक्त्रात् विशेषतः नैव अकृतज्ञः सुग्रीवः न षटः नापि दारुणः
दारुणः न एव अनृतकतः वीर न जिग्मश्च कपीश्वरः उपकारं कृतं वीरः न अपि अयं विस्मृतः कपिः रामेण वीरसुग्रीवः यद् अन्यैः दुष्करं रणे रामप्रसादात् कीर्तिं च कपिराज्यं च शाश्वतं प्राप्तवान् इह सुग्रीवः रुमां मां च परन्तप सुदुःखशायितः पूर्वं प्राप्य इदं सुखम् उत्तमं प्राप्तकालं न जानीते विश्वामित्रः यथा मुनिः घृताच्यां किल संसक्तः 10 वर्षाणि लक्ष्मणः अहो अमन्यथ धर्मात्मा विश्वामित्रः महामुनिः स हि प्राप्तं न जानीते कालं कालविदाम्बरः विश्वामित्रः महातेजा किं पुनर्यः पृथग्जनः देहधर्मगतस्य अस्य परिश्रान्तस्य लक्ष्मण अवितृप्तस्य कामेषु रामः चन्तुमिह अर्हति न च रोषवशं तात गन्तुमर्हसि लक्ष्मण निश्चयार्थम् अभिज्ञाय सहसा प्राकृतः यथा सत्त्वयुक्ता हि पुरुषाः त्वद्विदाः पुरुषर्षभ अविमृश्य न रोषस्य सहसा यान्ति वश्यतां प्रसादये त्वां धर्मज्ञ सुग्रीवार्थं समाहितः महान् रोषसमुत्पन्नः संरम्भः त्यज्यताम् अयं रुमां मां च अङ्गदं राज्यं धनधान्य पशूनि च रामप्रियार्थं सुग्रीवः त्यजेतीति मतिर्मम सम् आनेष्यति सुग्रीवः सीतया सह राघवं शशाङ्कम् इव रोहिण्या हत्वा तं राक्षस अधमं शतकोटिसहस्राणि लङ्कायां किल राक्षसाम् आयुधानि च 36 सहस्राणि शतानि च आहत्वा तांश दुर्दर्शान् राक्षसान् कामरूपिणः न शक्यः रावणः हन्तुं येन सा मैथिली कृता तं न शक्या रणे हन्तुम् असहायेन लक्ष्मण रावणः क्रूरकर्मा च सुग्रीवेण विशेषतः एवमाख्यातवान् वाली स हि अभिज्ञः हरीश्वरः आगमः तु न मे व्यक्तः श्रवात् तस्य ब्रवीमि अहं त्वत्सहायनिमित्तं हि प्रेषिता हरिपुङ्गवाः आनेतुं वानरान् युद्धे सुबहून् हरिपुङ्गवान् आनेतुं वानरान् तांश्च प्रतीक्षमाणो अयं विक्रान्तान् सुमहाबलान् राघवस्य अर्थसिद्ध्यर्थं न निर्याति हरीश्वरः कृता सुसंस्था सौमित्रे सुग्रीवेण पुरा यथा अद्य तैः वानरैः सर्वैः आगन्तव्यं महाबलैः ऋक्षकोटिसहस्राणि गोलाङ्गूलशतानि च अद्य त्वाम् उपास्यन्ति जहि कोपम् अरिन्दम कोट्यः अनेकाः तु काकुस्तकपीनां दीप्ततेजसां तव हि मुखमिदं निरीच्य कोपा शतजसमे नयने निरीक्षमाणाः हरिवरवनिता न यान्ति शान्तिं प्रथमभयस्य हि शङ्किताः स्म सर्वाः इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 35 सर्गः सीतारामाभ्यां नमः 36 सर्गः इत्युक्तः तारया वाक्यं प्रश्रितं धर्मसंहितं मृदुस्वभावः सौमित्रिः प्रतिजग्राह तद्वचः तस्मिन् प्रतिगृहीते तु वाक्ये हरिगणेश्वरः लक्ष्मणात् सुमखत्रासं वस्त्रं क्लिन्नम् इव अत्यजत् ततः कण्ठगतं माल्यचित्रं बहुगुणं महत् चिच्छेद विमतश्च आसीत् सुग्रीवः वानरेश्वरः स लक्ष्मणं भीमबलं सर्ववानरसत्तमः अब्रवीत् प्रश्रितं वाक्यं सुग्रीवः सम्प्रहर्षयन् प्रनष्टाश्रीश्च कीर्तिश्च कपिराज्यं च शाश्वतं रामप्रसादात् सौमित्रे पुनश्च आप्तम् इदं मया कः शक्तः तस्य देवस्य ख्यातस्य स्वेन कर्मणा तादृशं प्रतिकुर्वीत अंशेन अपि नृपात्मज सीता प्राप्स्यति धर्मात्मा वदिष्यति च रावणं सहायमात्रेण मया राघवः स्वेन तेजसा सहायकृत्यं हि किं तस्य येन 7 महाद्रुमाः गिरिश्च वसुधा चैव बाणेन एकेन दारिताः धनुर्विस्वारमाणस्य यस्य शब्देन लक्ष्मण स शैलाकम्पिताः भूमिः सहायैः किं नु तस्य वै अनुयात्रां नरेन्द्रस्य करिष्ये अहं नरश्चभ गच्छतो रावणं हन्तुं वैरिणं
स पुरस्सरं यदि किञ्चित् अतिक्रान्तं विश्वासात् पुण्यप्रणयेन वा प्रेष्यस्य क्षमितव्यं मे न कश्चित् न अपराध्यते इति तस्य ब्रुवाणस्य सुग्रीवस्य महात्मनः अभवत् लक्ष्मणः प्रीतः प्रेम्णा च इदमुवाचः सर्वथा हि मम भ्राता स नाथः वानरेश्वर त्वया नाथेन सुग्रीव प्रश्रितेन विशेषतः यस्ते प्रभावः सुग्रीव यश्च ते शौचं ईदृशम् अर्हः त्वं कपिराजस्य राज्यस्य श्रियं भोक्तुम् अनुत्तमां सहायेन च सुग्रीव त्वया रामः प्रतापवान् वदिष्यति रणे शत्रो न चिरात् न अत्र संशयः धर्मज्ञस्य कृतज्ञस्य सङ्ग्रामेषु अनिवर्तिनः उपपन्नं च युक्तं च सुग्रीव तव भाषितं दोषज्ञः सति सामर्थ्ये को अन्यः भाषितुमर्हति वर्जयित्वा मम ज्येष्ठं त्वं च वानरसत्तमः सदृशश्च असि रामेण विक्रमेण बलेन च सहायः दैवतैः दत्तः चिराय हरिपुङ्गव किं तु शीघ्रमितो वीरनिष्क्रम त्वं मया सह सान्त्वयस्य वयस्यं च भार्याहरणदुःखितं यच्च शोक अभिभूतस्य श्रुत्वा रामस्य भाषितं मया त्वं परुषाणि उक्तः तत्क्षमस्व सखे मम इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 37 सर्गः सीतारामाभ्यां नमः 37 सर्गः एवमुक्तस्तु सुग्रीवः लक्ष्मणेन महात्मना हनुमन्तं स्थितं पार्श्वे वचनं च इदमब्रवीत् महेन्द्र हिमवत् विन्ध्य कैलासशिखरेषु च मन्दरे पाण्डुशिखरे पञ्चशैलेषु ये स्थिताः तरुणादित्यवर्णेषु विराजमानेषु नित्यशः पर्वतेषु समुद्रान्ते पश्चिमस्यां तु ये दिशि आदित्यभवने चैव गिरौ सन्ध्या अभ्रसन्निभे पद्माचलवनं भीमाः संचिताः हरिपुङ्गवाः अम्बुदसङ्काशाः कुञ्जरेन्द्र महौजसः अञ्जने पर्वते चैव ये वसन्ति प्लवङ्गमाः महाशैलगुहावासाः वानराः कनकप्रभाः मेरुपार्श्वगताश्चैव ये च धूम्रगिरिं श्रिताः तरुणादित्यवर्णाश्च पर्वते ये महाअरुणे पिबन्तः मधुमैरेयं भीमवेगाः प्लवङ्गमाः वनेषु च सुरम्येषु सुगन्धिषु महत्सु च तापसाश्रमरम्येषु वनान्तेषु समन्ततः तान् त्वम् आनय क्षिप्रं पृथिव्यां सर्ववानरान् सामदानादिभिः कल्पैः वानरैः वेगवत्तरैः प्रेषिताः प्रथमं ये च मया अज्ञाता महाजवाः त्वरणार्थं तु भूयः त्वं सम्प्रेषय हरीश्वरान् ये प्रसक्ताश्च कामेषु दीर्घसूत्राश्च वानराः इह आनयस्व तान् शीघ्रं सर्वानेव कपीश्वरान् अहोभिः दशभिः ये च न आगच्छन्ति मम आज्ञया हन्तव्याः ते दुरात्मानः राजशासनदूषकाः शतानि अथ सहस्राणि कोट्यश्च मम शासनात् प्रयान्तु कपिसिंहानां निदेशे मम ये स्थिताः मेघपर्वतसङ्काशाः चादयन्तः इव अम्बरं घोररूपाः कपिश्रेष्ठाः यान्तो मत्शासनातितः ते गदिज्ञाः गतिं गत्वा पृथिव्यां सर्ववानराः आनयन्तु हरीन् सर्वान् त्वरिताः शासनात् मम तस्य वानरराज्यस्य श्रुत्वा वायुसुतः वचः दिक्षु सर्वासु विक्रान्तान् प्रेषयामास वानरान् ते पदं विष्णुविक्रान्तं पतत्रिज्योतिः अद्वगाः प्रयाताः प्रहिता राज्ञा हरयस्तु क्षणेन वै ते समुद्रेषु गिरिषु वनेषु च सरस्सु च वानरान् सर्वान् रामहेतोः अचोदयन् मृत्युकाल उपमस्य आज्ञां राजराजस्य वानराः सुग्रीवस्य आययुः श्रुत्वा सुग्रीव भयशङ्किताः ततस्ते अञ्जनसङ्काशाः गिरिः तस्मात् महाबलाः तिस्रः कोट्यः प्लवङ्गानां निर्ययुः यत्र राघवः अस्तं गच्छति यत्र अर्कः तस्मिन् गिरिवरे तद्रथाः सन्तप्तहेमवर्णाभाः तस्मात् कोट्यः दशच्युताः कैलासशिखरेभ्यश्च सिंहकेसरवर्चसां ततः कोटिसहस्राणि वानराणां समागमन् फलमूलेन जीवन्तः हिमवन्तम् उपाश्रिताः तेषां कोटिसहस्राणां सहस्रं समवर्तत अङ्गारकसमानानां भीमानां भीमकर्मणां विन्द्याद्वानरकोटीनां सहस्राणि अपतन् धृतं
क्षीरोदबेला निलयाः तमालवनवासिनः नारीकेल अशनाश्चैव तेषां संख्या न विद्यते वनेभ्यः गह्वरेभ्यश्च सरिद्भ्यश्च महाबलाः आगच्छत्वानरीसेना पिबन्तीव दिवाकरम् एतो त्वारयितुं याता वानराः सर्ववानरान् ते वीराः हिमवत्शैले ददृशुः तं महाद्रुमं तस्मिन् गिरिवरे पुण्ये यज्ञः माहेश्वरः पुरा देवमनस्तोषः बभूव सुमनोरमाः अन्ननिस्यन्दजातानि मूलानि च फलानि च अमृतस्वादुकल्पानि ददृशुः तत्र वानराः तदन्नसम्भवं दिव्यं फलमूलं मनोहरं यः कश्चित् सकृत् अश्नाति मासं भवति तर्पितः तानि मूलानि दिव्यानि फलानि च फलाशनाः औषधानि च दिव्यानि जगृहुः हरिपुङ्गवाः तस्माच्च यज्ञ आयतनात् पुष्पाणि सुरभीणि च आनिन्युः वानराः गत्वा सुग्रीव प्रियकारणात् ते तु सर्वे हरिवीराः पृथिव्यां सर्ववानरान् सञ्चोदयित्वा त्वरितं यूतानां जग्मुः अग्रतः ते तु तेन मुहूर्तेन कपयः शीघ्रचारिणः किष्किन्धां त्वरया प्राप्ताः सुग्रीवः यत्र वानरः ते गृहीत्वा औषधीः सर्वाः फलमूलं च वानराः तं प्रतिग्राहयामासुः वचनं च इदमब्रुवन् सर्वे परिसृताः शैलाः सरितश्च वनानि च पृथिव्यां वानराः सर्वे शासनात् उपयान्ति ते एवं श्रुत्वा ततो हृष्टः सुग्रीवः प्लवगाधिपः प्रतिजग्राह च प्रीतः तेषां सर्वम् उपायनम् इति श्रीमद् रामायणे वाल्मीकिआदिकाव्ये किष्किन्धाकाण्डे 37 सर्गः सीतारामाभ्यां नमः 38 सर्गः प्रतिगृह्य च तत्सर्वम् उपायनमुपाकृतं वानरान् सान्त्वयित्वा च सर्वानेव विसर्जयित्वा सहरीन् सहस्रान् कृतकर्मणः मेने कृतार्थमात्मानं राघवं च महाबलं स लक्ष्मणः भीमबलं सर्ववानरसम्मतम् अब्रवीत् प्रश्रितं वाक्यं सुग्रीवं सम्प्रहर्षयन् किष्किन्धाया विनिष्क्राम यदि ते सौम्य रोचते तस्य तद्वचनं श्रुत्वा लक्ष्मणस्य सुभाषितं सुग्रीवः परमप्रीतः वाक्यमेतदुवाचः एवं भवतु गच्छामस्तेयं त्वच्छासने मया तमेव मुक्त्वा सुग्रीवः लक्ष्मणं शुभलक्षणं विसर्जयामास तदा ताराद्याश्चैव योषितः येहि इति उच्चैः हरिवरान् सुग्रीवः समुदाहरत् तस्य तद्वचनं श्रुत्वा हरयः शीघ्रमायेयुः बद्ध अञ्जलिपुटाः सर्वे ये स्युः स्त्रीदर्शनक्षमाः तानुवाच ततः प्राप्तान् राजा अर्कसदृशप्रभः उपस्थापयत क्षिप्रं शिबिकां मम वानराः श्रुत्वा तु वचनं तस्य हरयः शीघ्रविक्रमाः सम् उपस्थापयामासुः शिबिकां प्रियदर्शनां तामुपस्थापितां दृष्ट्वा शिबिकां वानराधिपः लक्ष्मण आरुह्यतां शीघ्रम् इति सौमित्रिम् अब्रवीत् इत्युक्त्वा काञ्चनं यानं सुग्रीवः सूर्यसन्निभं बहुभिः हरिभिः युक्ताम् आरुरोह स लक्ष्मणः पाण्डुरेण आतपत्रेण ध्रियमाणेन मूर्धनि शुक्लैश्च बालव्यजनैः दूयमानैः समन्ततः शङ्खबेरी निनादैश्च बन्दिभिश्च अभिनन्दितः निर्ययो प्राप्य सुग्रीवः राज्यश्रियम् अनुत्तमाम् स वानरशतैः तीक्ष्णैः बहुभिः शस्त्रपाणिभिः परिकीर्णः ययौ तत्र यत्र रामः व्यवस्थितः स तं देशम् अनुप्राप्य श्रेष्ठं रामनिवेशितं निषेविताम् अवातरत् महातेजाः शिबिकायाः स लक्ष्मणः आसाद्य च ततो रामं कृत अञ्जलिपुटो अभवत् कृत अञ्जलौ स्थिते तस्मिन् वानराश्च अभवंस्तथा तटाकम् इव तं दृष्ट्वा रामः कुड्मलपङ्कजं वानराणां महत्सैन्यं सुग्रीवे प्रतिमानभूत् पादयोः पतितं मूर्ध्ना तम् उत्थाप्य हरीश्वरं प्रेम्णा च बहुमानात् च राघवः परिष्वज्य च धर्मात्मा निषीद इति ततो अब्रवीत् निषन्नं तं ततो दृष्ट्वा श्रितौ रामः अब्रवीत् ततः धर्मम् अर्थं च कामं च काले यस्तु निषेवते विभज्य सततं वीर स राजा हरिसत्तम हित्वा धर्मं तथार्थं च कामं यस्तु निषेवते स विक्षाग्रे यथा सुप्तः पतितः प्रतिबुध्यते
अमित्राणां वदे युक्तः मित्राणां सङ्ग्रहे रतः त्रिवर्गफलभोक्ता च राजा धर्मेण युज्यते उद्योगसमयस्तु एष प्राप्तः शत्रुनिषूदन सञ्चिन्त्यतां पिङ्गेश हरिभिः सह मन्त्रिभिः एवमुक्तस्तु सुग्रीवः रामं वचनमब्रवीत् प्रनष्टाश्रीश्च कीर्तिश्च कपिराज्यं च शाश्वतं त्वत्प्रसादात् महाबाहो पुनः प्राप्तमिदं मया तव देव प्रसादात् च भ्रातुश्च जयतां वर कृतं न प्रतिकुर्यात् यः पुरुषाणां हि दूषकः एते वानरमुख्याश्च शतशः शत्रुसूदन प्राप्तश्च आदाय बलिनः पृथिव्यां सर्ववानरान् ऋक्षाश्च वानराः शूरा गोलाङ्गूलाश्च राघव कान्तार वनदुर्गाणाम् अभिज्ञा घोरदर्शनाः देवगन्धर्वपुत्राश्च वानराः कामरूपिणः स्वैः स्वैः परिवृताः सैन्यैः वर्तन्ते पतिराघव शतैः शतसहस्रैश्च वर्तन्ते कोटिभिः तथा अयुतैश्च आवृता वीर शङ्कुभिश्च परन्तप अर्बुदशतैः मध्यैश्च आन्त्यैश्च वानराः समुद्राश्च परार्धाश्च हरयः हरियूतपाः आगमिष्यन्ति ते राजन् महेन्द्रसमविक्रमाः मेघपर्वतसंकाशाः मेरुविन्ध्यकृत आलयाः ते त्वाम् अभिगमिष्यन्ति राक्षसं योद्धुमाहवे निहत्य रावणं युद्धे हि आनयिष्यन्ति मैथिलीं ततः समुद्योगमवेक्ष्य वीर्यवान् हरिप्रवीरस्य निदेशवर्तिनः बभूव हर्षाद् वसुधाधिप आत्मजः प्रबुद्धनीलोत्फलतुल्यदर्शनः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 38 सर्गः। सीतारामाभ्यां नमः। 39 सर्गः। इति ब्रुवाणं सुग्रीवं रामः धर्मभृतां वरः बाहुभ्यां सम्परिष्वज्य प्रत्युवाच कृताञ्जलिं यदि इन्द्रः वर्षते वर्षं न तच्चित्रं भविष्यति आदित्यः असौ सहस्रांशुः कुर्याद्भीतिविरं नवः चन्द्रमा रजनीं कुर्यात् प्रभया सौम्य निर्मलां त्वद्विदः वापि मित्राणां प्रीतिं कुर्यात् परन्तप एवं त्वयि न तच्चित्रं भवेत् यत् सौम्य शोभनं जानामि अहं त्वां सुग्रीव सततं प्रियवादिनं त्वत्सनातः सखे सङ्ख्ये जेतास्मि सकलान् अरीन् त्वमेव मे सुहृत्मित्रं साहाय्यं कर्तुमर्हसि जहार आत्मविनाशाय मैथिलीं राक्षस अधमः वञ्चयित्वा तु पौलोमीम् अनुह्लादः यथाशचीं न चिरात् तं वदिष्यामि रावणं निशितैः शरैः पौलोम्याः पितरं दृप्तं शतक्रतु इव अरिहः एतस्मिन्नन्तरे चैव रजः सम अभिवर्तत उष्णतीव्रां सहस्रांशोः छादयत् गगने प्रभां दिशपर्याकुलाश्च आसन् तमसा तेन दूषिताः चचाल च मही सर्वाः सशैलवनकानना ततो नगेन्द्रसङ्काशैः तीक्ष्णदंष्ट्रैः महाबलैः कृष्णासञ्छादिता भूमिः असङ्ख्यैः प्लवङ्गमैः निमेष अन्तरमात्रेण ततस्तैः हरियूतपैः कोटिशतपरिवारैः वानरैः हरियूतपैः नादेयैः पार्वतेयैश्च सामुद्रैश्च महाबलैः हरिभिः मेघनिर्ह्लादैः अन्यैश्च वनवासिभिः तरुणादित्यवर्णैश्च शशिगौरैश्च वानरैः पद्मकेसरवर्णैश्च श्वेतैः हेमकृत आलयैः कोटिसहस्रैः देशभिः श्रीमान् परिवृतः तदा वीरः शतबलिर्नाम वानरप्रत्यदृश्यत ततः काञ्चन शैलाभः ताराया वीर्यवान् पिता अनेकैः बहुसाहस्रैः कोटिभिः प्रत्यदृश्यत तथा अपरेण कोटीनां सहस्रेण समन्वितः पिता रुमायाः सम्प्राप्तः सुग्रीवश्वशुरः विभुः पद्मकेसरसङ्काशः तरुण अर्कनिवाननः बुद्धिमान् वानरश्रेष्ठः सर्ववानरसत्तमः अनेकैः बहुसाहस्रैः वानराणां समन्वितः पिता हनुमतः श्रीमान् केसरी प्रत्यदृश्यत
गोलाङ्गूलमहाराजः गवाक्षः भीमविक्रमः वृतः कोटिसहस्रेण वानराणाम् अदृश्यत ऋक्षाणां भीमवेगानां धूम्रः शत्रुनिबर्हणः वृतः कोटिसहस्राभ्यां द्वाभ्यां समभिवर्तत महा अचलनिभैः घोरैः पनसः नाम यूतपः जगाम महावीर्यः तिसृभिः कोटिभिः वृतः नीलाञ्चनचय आकारः नीलः नाम एष यूतपः अदृश्यत महाकायः कोटिभिः दशभिः वृतः ततः काञ्चन शैलाभः गवयः नाम यूतपः आजगाम महावीर्यः कोटिभिः पञ्चभिः वृतः दरीमुखश्च बलवान् यूतपः अभ्याययौ तदा वृतः कोटिसहस्रेण सुग्रीवं सम् अवस्थितः मैन्दश्च द्विदश्च उभौ अश्विपुत्रौ महाबलौ कोटिसहस्रेण वानराणाम् अदृश्यताम् गजश्च बलवान् वीरः तिसृभिः कोटिभिः वृतः जगाम महातेजाः सुग्रीवस्य समीपतः रुक्षराजः महातेजा जाम्बवान् नामतः कोटिभिर्दिशभिः व्याप्तः सुग्रीवस्य वशे स्थितः रुमणः नाम तेजस्वी विक्रान्तैः वानरैः वृतः आगतः बलवान् स्तूर्णं कोटिशतसमावृतः ततः कोटिसहस्राणां सहस्रेण शतेन च पृष्ठतः अनुगतः प्राप्तः हरिभिः गन्धमादनः ततः पद्मसहस्रेण वृतः शङ्कुशतेन च युवराजः अङ्गदः प्राप्तः पितुस्तुल्यपराक्रमः ततस्ताराद्युतिः तारः हरिभिः भीमविक्रमैः पञ्चभिः हरिकोटिभिः दूरतः पर्यदृश्यत इन्द्रजानुः कविः वीरः यूतपः प्रत्यदृश्यत एकादशानां कोटीनाम् ईश्वरः तैश्च संवृतः ततो रम्भः तु अनुप्राप्तः तरुण आदित्यसन्निभः अयुतेन वृतश्चैव सहस्रेण शतेन च ततो यूतपतिर्वीरः दुर्मुखः नाम वानरः प्रत्यदृश्यत कोटिभ्यां द्वाभ्यां परिवृतो बली कैलासशिखर आकारैः वानरै भीमविक्रमैः वृतः कोटिसहस्रेण हनुमान् प्रत्यदृश्यत नलश्चापि महावीर्यः संवृतः द्रुमवासिभिः कोटिशतेन सम्प्राप्तः सहस्रेण शतेन च ततो दधिमुखः श्रीमान् कोटिभिः दशभिः वृतः सम्प्राप्तो अभिनन्दन् तस्य सुग्रीवस्य महात्मनः शरभः कुमुदः वह्निः वानरो रंहः एव च एते च अन्ये च बहवः वानराः कामरूपिणः आवृत्य पृथिवीं सर्वां पर्वतां शवनानि च यूतपाः सम् अनुप्राप्ताः येषां संख्या न विद्यते आगताश्च विनिविष्टाश्च पृथिव्यां सर्ववानराः आप्लवन्तः प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः अभ्यवर्तन्त सुग्रीवं सूर्यम् अभ्रगणा इव कुर्वाणा बहुशब्दांश्च प्रकृष्टाः बाहुशालिनः शिरोभिः वानरेन्द्राय सुग्रीवाय नवेदयन् अपरे वानरश्रेष्ठाः सङ्गम्य च यथोचितं सुग्रीवेण समागम्य स्थिताः प्राञ्जलयस्तथा सुग्रीवः त्वरितः रामे सर्वान् वानरर्षभान् निवेदयित्वा धर्मज्ञः स्थितः प्राञ्जलिरब्रवीत् यदा सुखं पर्वतनिर्जरेषु वनेषु सर्वेषु च वानरेन्द्राः निवेशयित्वा विधिवत् बलानि बलं बलज्ञः प्रतिपत्तुम् ईष्टे इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 49 सर्गः सीतारामाभ्यां नमः 40 सर्गः अथ राजा समृद्धार्थः सुग्रीवः प्लवगेश्वरः उवाच नरशार्दूलं रामं परबल अर्दनम् आगता विनिविष्टाश्च बलिनः कामरूपिणः वानरेन्द्राः महेन्द्राभाः ये मद्विषयवासिनः ते इमे बहुविक्रान्तैः बलिभिः भीमविक्रमैः आगता वानराः घोराः दैत्यदानवसन्निभाः ख्यातकर्म अपदानाश्च बलवन्तः जितक्लमाः पराक्रमेषु विख्याताः व्यवसायेषु च उत्तमाः पृथिवी अम्बुचराः राम नाना नगनिवासिनः कोटियोद्धाश्च इमे प्राप्ताः वानराः तव किङ्कराः निदेशवर्तिनः सर्वे गुरुहिते स्थिताः अभिप्रेतम् अनुष्ठातुं
तव षक्ष्यन्ति अरिन्दम ते इमे बहुसाहस्रैः अनीकैः भीमविक्रमैः आगता वानराः घोराः दैत्यदानिव सन्निभाः यन्मन्यसे नरव्याघ्रप्राप्तकालं तदुच्यतां त्वत्सैन्यं त्वद्वशे युक्तम् आज्ञापयितुमर्हसि काममेषा येषाम् इदं कार्यं विदितं मम तत्त्वतः तथापि तु यथा युक्तम् आज्ञापयितुमर्हसि यथा ब्रुवाणं सुग्रीवं रामो दशरथात्मजः बाहुभ्यां सम्परिष्वज्य इदं वचनमब्रवीत् ज्ञायतां सौम्य वैदेही यदि जीवति वा न वा सा च देशो महाप्राज्ञा यस्मिन् वसति रावणः अधिगम्यतु वैदेहीं निलयं रावणस्य च प्राप्तकालं विधास्यामि तस्मिन् काले सह त्वया न अहमस्मिन् प्रभुः कार्ये वानरेन्द्र न लक्ष्मणः त्वम् अस्य हेतुः कार्यस्य प्रभुश्च प्लवगेश्वर त्वमेव आज्ञापय विभो मम कार्यविनिश्चयं त्वं हि जानासि मे कार्यं मम वीर न संशयः सुहृद्वितीयः विक्रान्तः प्राज्ञः कालविशेषवित् भवान् अस्मद् हिते युक्तः सुहृद् आप्तः अर्थवित्तमः एवमुक्तस्तु सुग्रीवः विनतं नाम यूतपम् अब्रवीद् रामसान्निध्ये लक्ष्मणस्य च धीमतः शैलाभं मेघनिर्घोषम् ऊर्जितं प्लवगेश्वरं सोमसूर्यनिभैः सार्धं वानरैः वानरोत्तम देशकाल नयैः युक्तः विज्ञः कार्यविनिश्चये वृतः शतसहस्रेण वानराणां तरस्विनाम् अधिगच्छादिशं पूर्वां स शैलवनकाननां तत्र सीतां च वैदेहीं निलयं रावणस्य च मार्गद्वं गिरिदुर्गेषु वनेषु च नदीषु च नदीं भागीरथीं रम्यां सरयूं कौशिकीं तथा कालिन्दीं यमुनां रम्यां यामुनं च गिरिं सरस्वतीं च सिन्धुं च शोणं मणिनिबोधकम् महीं कालमहीं चापि शैलकाननशोभितां ब्रह्ममालान् विदेहांश्च मालवान् काशीकोसलान् मागधांश्च महाग्रामान् पुण्ड्रान्स्तु अंगान् तथैव च भूमिं च कोशकाराणां भूमिं च रजताकरां सर्वं च तद्विचेतव्यं मार्गयद्भिः ततस्ततः रामस्य दयितां भार्यां सीतां दशरथस्नुषां समुद्रम् अवगाढांश्च पर्वतान् पत्तनानि च मन्दरस्य च ये कोटिं संश्रिताः केचित् आलयाः कर्णप्रावरणाश्चैव तथा चापि ओष्ठकर्णिकाः घोरलोहमुखाश्चैव जवनाश्च एकपादकाः अक्षया बलवन्तश्च तथैव पुरुष अदकाः किराताः तीक्ष्णचूडाश्च हेमाभाः प्रियदर्शनाः आममीनाशनाश्चापि किराता द्वीपवासिनः अन्तर्जलचराः घोराः नरव्याघ्राः इति स्मृताः एतेषामाश्रयाः सर्वे विचेयाः काननौकसः गिरिभिः ये च गम्यन्ते प्लवेन च यत्नवन्तः यवद्वीपं सप्तराज उपशोभितं सुवर्णरूप्यकद्वीपं स्वर्ण आकरमण्डितं यवद्वीपम् अतिक्रम्य शिशिरः नाम पर्वतः दिवं स्पृशति शृङ्गेण देवदानवसेवितः एतेषां गिरिदुर्गेषु प्रयातेषु वनेषु च मार्गद्वं शगिताः सर्वे रामपत्नीं यशस्विनीं ततो रक्तजलं प्राप्य शोणाख्यं शीघ्रवाहिनं गत्वा पारं समुद्रस्य सिद्धचारणसेवितं तस्य तीर्थेषु रम्येषु विचित्रेषु वनेषु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः पर्वतप्रभवा नद्यः सुभीम बहुनिष्कुटाः मार्गितव्या धरीमन्तः पर्वताश्च वनानि च ततः समुद्रद्वीपांश सुभीमान् द्रष्टुमर्हत ऊर्मिमन्तं महारौद्रं क्रोशन्तम् अनिल उद्धतं तत्र असुराः महाकायाः छायां गृह्णन्ति नित्यशः ब्रह्मणा समनुज्ञाताः दीर्घकालं बुभुक्षिताः तं कालमेघप्रतिमं महाउरगनिषेवितम् अभिगम्य महानादं तीर्थेन एव महोदधिं ततो रक्तजलं भीमं लोहितं नाम सागरं गत्वा प्रेक्षयत तां चैव बृहतीं कुटशाल्मलीं
गृहं च वैनतेयस्य नानारत्नविभूषितं तत्र कैलाससङ्काशं विहितं विश्वकर्मणा तत्र शैलनिभा भीमा मन्देहा नाम राक्षसाः शैलशृङ्गेषु लम्बन्ते नानारूपा भयावहाः ते पतन्ति जले नित्यं सूर्यस्य उदयनं प्रति अभितप्ताः स्म सूर्येण लम्बन्ते स्म पुनः पुनः निगता ब्रह्मतेजोभिः अहनि राक्षसाः ततः पाण्डुरमेघाभं क्षीरोदं नाम सागरं गत्वा द्रक्ष्यत दुर्दर्शाः मुक्ताहारमिव ऊर्मिभिः तस्य मध्ये महान् श्वेतः ऋषभः नाम पर्वतः दिव्यगन्धैः कुसुमितैः आचितैश्च नगैः वृतः सरश्च राजतैः पद्मैः ज्वलितैः हेमकेसरैः नाम्ना सुदर्शनं नाम राजहंसैः समाकुलं विबुधाश्चारणाः यक्षाः किन्नराश्च अप्सरोगणाः हृष्टाः समधिगच्छन्ति नलिनीं तां रिरिंसवः क्षीरोदं समुत्सम् अतिक्रम्य तदा द्रक्ष्यत वानराः जलोदं सागरं शीघ्रं सर्वभूतभयावहं तत्र तत्कोपजं तेजः कृतं हयमुखं महत् अस्य आहुः तन्महावेगम् ओदनं सचराचरं तत्र विक्रोशतां नादः भूतानां सागर ओकसा श्रूयते च असमर्थानां दृष्ट्वा अभूत् वडवामुखम् स्वादु उदस्य उत्तरे तीरे योजनानि 13 जातरूपशिलो नाम मुसुमहान् कनकप्रभः तत्र चन्द्रप्रतीकाशं पन्नगं धरणीधरं पद्मपत्रविशालाक्षं ततो द्रक्ष्यत वानराः आसीनं पर्वतस्य अग्रे सर्वदेव नमस्कृतं सहस्रशिरसं देवम् अनन्तं नीलवाससं त्रिशिराः काञ्चनः केतुस्थालस्तस्य महात्मनः केतुः ताळः तस्य महात्मनः स्थापितः पर्वतस्य अग्रे विराजति स वेदिकः पूर्वस्यां दिशि निर्माणं कृतं तत् त्रिदेश्वरैः ततः परं हेममयः श्रीमान् उदयपर्वतः तस्य कोटिः दिवं स्पृष्ट्वा शतयोजनम् आयथा जातरूपमयी दिव्या विराजति स वेदिका सालैः तालैः तमालैश्च कर्णिकारैश्च पुष्पितैः जातरूपमयै दिव्यैः शोभते सूर्यसन्निभैः तत्र योजनविस्तारम् उश्रितं 10 योजनं शृङ्गं सौमनसं नाम जातरूपमयं ध्रुवं तत्र पूर्वं पदं कृत्वा पुरा विष्णुः त्रिविक्रमे द्वितीयं शिखरे मेरोः चकार पुरुषोत्तमः उत्तरेण परिक्रम्य जम्बूद्वीपं दिवाकरः दृश्यः भवति भूयिष्ठं शिखरं तन्महा उश्रयं तत्र वैकानसा नाम बालकिल्याः महर्षयः प्रकाशमाना दृश्यन्ते सूर्यवर्णाः तपस्विनः अयं सुदर्शनो द्वीपः पुरो यस्य प्रकाशते तस्मिन् तेजश्च चक्षुश्च सर्वप्राणभृताम् अपि शैलस्य तस्य पृष्ठेषु कन्दरेषु वनेषु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः काञ्चनस्य च शैलस्य सूर्यस्य च महात्मनः आविष्टा तेजसा सन्ध्या पूर्वारक्ता प्रकाशते पूर्वमेतत्कृतं द्वारं पृथिव्या भुवनस्य च सूर्यस्य उदयनं चैव पूर्वा हि एषा दिगुच्यते तस्य शैलस्य पृष्ठेषु निर्जरेषु गुहासु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः ततः परम अगम्या स्यात् दिक्पूर्वा 13 आवृता रहिता चन्द्रसूर्याभ्याम् अदृश्य तमसावृता शैलेषु तेषु सर्वेषु कन्दरेषु नदीषु च ये च न उक्ताः मयोद्देशा विजयात्तेषु जानकी एतावद्वानरैः शक्यं गन्तुं वानरपुङ्गवाः भास्करम् अमर्यादं न जानीमः ततः परम् अभिगम्य तु वैदेहीं निलयं रावणस्य च मासे पूर्णे निवर्तद्वम् उदयं प्राप्य पर्वतम् ऊर्ध्वं मासात् न वस्तव्यं वसन् वद्यो भवेत् मम सिद्धार्थाः सन्निवर्तद्वम् अधिगम्य च मैथिलीं महेन्द्रकान्तां वनषण्डमण्डितां दिशं चरित्वा निपुणेन वानराः अवाप्य सीतां रघुवंशजप्रियां ततो निवृत्ताः सुखिनो भविष्यत। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 40 सर्गः। सीतारामाभ्यां नमः।